गणेश ग्रह नक्षत्र योगिनी राशिरूपिणी देवी मन्त्रमयी नौमि मातृकां पीठरूपिणी प्रणमामि महादेवी मातृकां परमेश्वरी कालहल्लोलकलनाशमकारिणी यदक्षरैकमात्रेऽपि संसिद्धे सदधते नरः रक्षिताक्षेन्दु गन्धर्प शङ्करानल विष्णुभिः यदक्षर शशिज्योत्स्ना मण्डितं भुवनत्रयम् वन्दे सर्वेश्वरीं देवीं महाश्री सिद्धमातृकाम् यदक्षर महासूत्र प्रोतमेतज्जगत्त्रयम् ब्रह्माण्डादिकटाहान्तं तां वन्दे सिद्धमातृकाम् यदेकादशमाधारं बीजं कोणत्रयोद्भवम् ब्रह्माण्डादिकटाहान्तं जगदद्यापि दृश्यते अकजादिकतोन्नद्धपयशाक्षरवर्गिणीं ज्येष्ठाग्रबाहुपादाग्रमध्यस्वान्तर्निवासिनीं कामीकाराक्षरोद्धारां सारात् सारां परात्परां प्रणमामि महादेवीं परमानन्दरूपिणीम् अद्यापि यस्याजानन्ति न मनागपि देवताः केयं तस्मात् भगेनेति स्वरूपा रूपभावना वन्दे तामहमक्षय्यां शकाराक्षररूपिणीं देवीं पुलकलोल्लास प्रोलसन्तीं परां शिवां वर्गानुक्रमयोगेन यस्यां मात्रष्टकं स्थितं वन्दे तामष्टवर्गोऽथ महासिद्ध्यष्टकेश्वरीं कामपूर्णजगाराख्य श्रीपीठान्तर्निवासिनीं चतुराज्ञाकोशभूतां नौमि श्रीत्रिपुरामहम् इति द्वादशभिश्लोकैः स्तवनं सर्वसिद्धिकृत् देव्या शखण्डरूपाया स्तवनं तव दद्यतः भूमौ स्खलितपादानां भूमिरेवावलम्बनम्